ईपीजी पाठशालायाः कृते स्वागतं व्याहरामि। अहं तिरुपतिस्थ राष्ट्रीयसंस्कृतविद्यापीठे व्याकरणविभागे आचार्यरूपेण कार्यं कुर्वन्नस्मि। मम नाम राणी लक्ष्मीनरसिंहशास्त्री इति। अहमिदानीं नागेशेन विरचिते लघुमञ्जूषा ग्रन्थे लक्षणाप्रकरणम् अधिकृत्य अत्र किञ्चित् प्रस्तोतुम् इच्छामि। तत्र अस्मिन् लक्षणाप्रकरणे एते विषयाः अत्र मया प्रस्तूयन्ते। लक्षणायाः आवश्यकता का वर्तते, लक्षणा नाम का भवति, लक्षणाविषये नैयायिकानाम् अभिप्रायः कः, तथा मीमांसकानाम् अभिप्रायः कः, लक्षणा अन्यैः अङ्गीक्रियते वा न वा, तत्र वैयाकरणाः अपि लक्षणाम् अङ्गीकुर्वन्ति वा इत्येते अंशाः अत्र मया इदानीं प्रस्तूयन्ते। तत्र इतः पूर्वं नागेशभट्टेन ग्रन्थस्य प्रारम्भे वृत्तिस्त्रिधा शक्तिर्लक्षणा व्यञ्जना च इति वृत्तेः त्रैविध्यं प्रतिपाद्य सा च वृत्तिः त्रिधा भवति, शक्तिः लक्षणा व्यञ्जना इति प्रतिपाद्य प्रथमतः शक्तिः नाम का भवति इति विचार्य नैयायिकोक्तम् उक्तां लक्षणां तत्र प्रथमतः अस्माच्छब्दाद् अयमर्थो बोद्धव्यः, इदं पदम् इममर्थं बोधयतु इति ईश्वरेच्छाशक्तिः इति ईश्वरेच्छारूपशक्तिं प्रथमतः निरूप्य अनन्तरं तत्र कांश्चित् दोषानपि प्रतिपाद्य अनन्तरं स्वीयं लक्षणं तस्मात् पदार्थयोः वाच्यवाचकभावापरपर्याया सम्बन्धान्तरमेव शक्तिः इत्यावन् रूपेण शक्तिविषये स्वीयं प्रतिपादनं कृतवान्। अनन्तरं तत्रैव शक्तेः विषये पुनः शक्तिः न अपभ्रंशेषु शक्तिः अस्ति वा न वा, एवं शक्तेः त्रैविध्यं साचय्यं संयोगादिभिः संयोगो विप्रयोगश्च साहचर्यं विरोधिता इत्यादिभिः शक्तिनियामकाः इत्येतादृशं सर्वमपि तत्र निरूप्य अनन्तरं लक्षणाप्रकरणे तत्र प्रथमतः लक्षणा आवश्यकता अस्ति वा न वा इति विचारं प्रारब्धवान्। तत्र प्रथमतः सर्वे सर्वार्थवाचकाः इति अभियुक्तोक्तिं स्वीकृत्य सर्वे शब्दाः सर्वान् अर्थान् बोधयन्ति चेत् तर्हि गङ्गायां घोषः इत्यादिष्वपि गङ्गाशब्देनैव तटरूपार्थप्रतीतिः भवति। यतः सर्वे शब्दाः सर्वान् अर्थान् बोधयन्ति, सर्वे सर्वार्थवाचकाः इति। एवञ्च लक्षणायाः आवश्यकता अस्ति वा न वा इत्याशङ्क्य सर्वे सर्वार्थवाचकाः इति अभियुक्तोक्तिः अस्मान् उद्दिश्य न प्रवृत्ता वर्तते। यतः प्रसिद्धान् परापरज्ञान् योगिनः उद्दिश्य तद्वाक्यं प्रवर्तते। अतः योगिनां सर्वार्थवाचकत्वज्ञाने सत्यपि अस्मदादीनां तदभावात् लक्षणायाः आवश्यकता वर्तते एव इति प्रतिपादितवान्। एवञ्च लक्षणा अस्मदादीन् उद्दिश्य प्रवृत्ता वर्तते। सर्वे सर्वार्थवाचकाः इति वचनं तावत् अस्मदादीन् उद्दिश्य न प्रवृत्तम्, अतः अवश्यं लक्षणा अङ्गीकर्तव्या एव इति निर्धारणं कृतवान्। तर्हि लक्षणा नाम का भवति, लक्षणायाः किं वा लक्षणम् इत्याशङ्क्य अन्वयाद्यनुपपत्तिज्ञानपूर्वकं शक्यत्वेन गृहीतार्थसम्बन्धज्ञानेन उद्बुद्धशक्तिसंस्कारतो बोधे लक्षणा इति शक्तिसंस्कारतः यः बोधः सा लक्षणा इति लक्षणं कथितवान्। प्रधानतया लक्षणायाः उदाहरणरूपेण गङ्गायां घोषः इति सर्वैः उदाहरणं प्रदर्श्यते। तत्र गङ्गायां घोषः इत्युदाहरणे गङ्गाशब्दस्य भगीरथखाथावच्छिन्न जलप्रवाहरूपः अर्थः स्वीक्रियते। नाम जलप्रवाहरूपः अर्थः इति प्रसिद्धः अर्थः,
भगीरथखातावच्छिन्नजलप्रवाहः अर्थः इत्यपि व्याख्यानेषु गङ्गाशब्दस्य अर्थरूपेण लिख्यते। तस्मिन् जलप्रवाहे घोषः इति वाक्यस्य अस्य प्रयोगस्य गङ्गायां घोषः इति प्रयोगस्य अर्थः। तर्हि गङ्गाशब्देन प्रवाहरूपार्थः स्वीक्रियते चेत् तस्मिन् प्रवाहरूपार्थे घोषः घोषशब्दस्य जनावासप्रदेशः अर्थः। तर्हि जनावासप्रदेशरूपघोषस्य असम्भवात् कथम् अन्वयः भवति? गङ्गाप्रवाहे जलप्रवाहे कथं जनावासप्रदेशरूपघोषः सम्भवति इति तत्र प्रथमतः अनेन आभ्यां शब्दाभ्यां यः अर्थः प्रतिपाद्यते जलप्रवाहे घोषः इति अयम् अर्थः एव सङ्गतः न भवति इति अन्वयस्य नोपत्तिर्भवति इति चेत् सत्यम्। अतः अन्वयानुपत्तिज्ञानपूर्वकम् अतएव लक्षणे अन्वयाद्यनुपत्तिज्ञानपूर्वकम् इति प्रयुक्तं। यत्र अन्वयस्य अनुपपत्तिः भवति तत्रैव लक्षणायाः आवश्यकता वर्तते। यदि अन्वयस्य उपपत्तिर्भवति तर्हि शक्त्या एव तत्र अर्थबोधो भवति। अतः यत्र अन्वय अनुपपत्तिः भवति तादृश अन्वय अनुपपत्तिज्ञानपूर्वकं शक्यत्वेन, शक्यः नाम शब्देन यः प्रसिद्धः अर्थः बोध्यते सः शक्यः। तत् शक्यत्वेन नाम गङ्गाशब्दस्य शक्तिविषयत्वेन ज्ञातः यः अर्थः भगीरथखातावच्छिन्नजलप्रवाहादिः तेन यः सम्बन्धः सामीप्यादिः, यतः जलप्रवाहेन सम्बन्धः सामीप्यादिसम्बन्धं पुरस्कृत्य तटस्य वर्तते। अतः तेन यः सम्बन्धः सामीप्यादिः तस्य यत् ज्ञानं स्मरणात्मकं जलसमीपवर्ति तटम् इत्याकारकं तेन उद्बुद्धः यः शक्तिविषयकसंस्कारः तज्जन्यबोधस्थले लक्षणा इति उच्यते। एवञ्च यत्र अन्वयस्य अनुपत्तिः भवति तत्र यः प्रसिद्धः शक्यार्थः तेन शक्यार्थेन गृहीतः यः सम्बन्धः तेन सम्बन्धेन यस्य अन्वयः वर्तते तत्रैव ज्ञानेन शक्ति संस्कारज्ञानेन अनेन अस्य सम्बन्धः भवति इति प्रवाहरूपार्थं स्वीकृत्य तेन प्रवाहेन सम्बन्धः सामीप्यादिसम्बन्धः तटस्य वर्तते इति हेतोः गङ्गाशब्देन तटरूपार्थः स्वीक्रियते इति तटः लक्षणया बोध्यते। एवञ्च अन्वयाद्यनुपपत्तिज्ञानपूर्वकं शक्यत्वेन गृहीतार्थसम्बन्धज्ञानेन उद्बुद्धशक्तिसंस्कारतो बोधः लक्षणा इति व्यवहारः भवति। तर्हि एवञ्च इदानीं गङ्गायां घोषः इत्यादि प्रयोगेषु गङ्गाशब्देन प्रवाहरूपार्थं स्वीकृत्य प्रवाहे घोषस्य असम्भवात् उपपत्तेः असम्भवात् तत्र अन्वय अनौपत्य प्रवाहेन सम्बद्धः यः सम्बन्धं तीरं सामीप्यादिसम्बन्धं पुरस्कृत्य तीरं स्वीकृत्य गङ्गाशब्दः तीररूपार्थं बोधयति। एवञ्च गङ्गायास्तीरे घोषः इत्यर्थः अनया लक्षणया बोध्यते। किन्तु सर्वेषाम् एतादृशलक्षणारूपार्थः नैव सम्भवति। अतः तत्र पुनः पृच्छति एतादृशलक्षणाज्ञानबोधनार्थं किम् आवश्यकं भवति इति चेत् तत्तत् शक्तिसंस्कारश्च ईदृशस्थले जन्मान्तरीयोऽपि। तत्र पृच्छति गङ्गायां घोषः इति प्रयोगश्रवणेन केषाञ्चिदेव तीररूपार्थप्रतीतिः भवति, न तु सर्वेषां। तर्हि लक्षणायाः अङ्गीकारे तु सर्वेषामपि लाक्षणिकतटरूपार्थप्रतीतिः भवितव्या। किन्तु तथा सर्वेषामपि लाक्षणिकार्थप्रतीतिः भवति वा इति चेत् तस्य समाधानं एवमुच्यते तत्तच्छक्तिसंस्कारश्च ईदृशस्थले जन्मान्तरीयोऽपि। तत्तत् शक्तिसंस्कारश्च ईदृशस्थले जन्मान्तरीयोऽपि गृह्यते। अत एव बालानां तिरश्चाञ्च वाक्यश्रवण अनन्तरम् अर्थबोधः केषाञ्चित् भवत्येव। बालकाः अभ्यासवशात्
मात्रा ये शब्दाः उच्चार्यन्ते तान् शब्दान् अवगन्तुं प्रभवन्ति पुनः उच्चार्यन्ति तेषां बोधः कथं भवति तत्र यथा जन्मान्तरीयसंस्कारः अङ्गीक्रियते तद्वदत्रापि प्रयोगश्रवण अनन्तरं लक्षणया बोधः भवति वा न वा इति चेत् तत्र जन्मान्तरीयसंस्कारम् अनुसृत्यैव तेषां बोधः भवति। अत्र अन्वयाद्यनोपत्तिज्ञानपूर्वकम् इति कथितमस्ति किन्तु वस्तुतः तात्पर्यानुपत्तिरेव लक्षणाबीजं भवति न तन्वयानुपत्तिः। यतः काकेभ्यो दधिरक्ष्यताम् इति वाक्यं प्रयुज्यते मात्रा माता बालकमुद्दिश्य अस्य दध्नः संरक्षणं करोतु काकाः आगच्छन्ति चेत् काकेभ्यः दध्नः संरक्षणं करोतु इति वदति। सः बालकः चिन्तयति काकेभ्यः इति मात्रा उक्तं चेदपि अत्र दध्युपघातकाः ये अन्ये वर्तन्ते तेभ्यः सर्वेभ्यः मया दध्नः संरक्षणं कर्तव्यं भवति खलु इति चिन्तयति। एवञ्च अत्र अन्वयानुपत्तिः नास्ति। काकेभ्यो दधिरक्ष्यताम् इत्यत्र काकशब्दः प्रसिद्धकाकं बोधयत्येव इति अन्वयस्य अनुपत्तिः नास्ति। किन्तु मातुः अभिप्रायः कः भवति इति चेत् दध्युपघातकाः ये वर्तन्ते तेभ्यः सर्वेभ्यः दध्नः संरक्षणमेव मातुः अभिप्रायः इति हेतोः अत्र अन्वयानुपत्तिः लक्षणाबीजमिति वक्तुं न शक्यते। अतः तात्पर्यानुपत्तिरेव लक्षणाबीजम् इति सर्वैः अङ्गीकर्तव्यं। यतः काकेभ्यो दधिरक्ष्यतामित्यादौ अन्वयानुपत्तेः असम्भवात् तात्पर्यानुपत्तिरेव लक्षणाबीजं भवति। एतदेव मूले एवम् उक्तं वस्तुतः तात्पर्यानुपत्तिरेव तद्बीजम् अन्यथा गंगायां घोषः इत्यादौ घोषादिपदे एव मकरादिलक्षणापत्तिः तावताप्यन्वयानुपत्तिपरिहारात् इति कथितम्। एवञ्च तात्पर्यानुपत्तिः लक्षणाबीजं भवति। एवम् उच्यते चेत् गंगायां घोषः इत्यत्र गंगाशब्दस्य तीररूपार्थः स्वीकर्तुं शक्यते। अन्वयानुपत्तिमेव स्वीकृत्य तात्पर्यानुपत्तिः लक्षणाबीजमिति नोच्यते चेत् गंगायां घोषः इत्यादौ तत्र घोषादिपदे एव कदाचित् मकरादिलक्षणापत्तिः तत्र एवमुच्यते। अन्यथा नाम वस्तुतः तात्पर्यानुपत्तेः लक्षणाबीजत्व अनङ्गीकारे गंगाशब्दस्य यथा लक्षणया तेर्रूपार्थप्रतीतिः तथा घोषशब्दस्यापि लक्षणया मीनमकरशैवालादिरूपार्थप्रतीतिः स्यात्। यतः अस्माभिः गंगाशब्दः स्वीयं मुख्यम् अर्थं परित्यज्य प्रवाहरूपं तीर्रूपार्थं बोधयति इति उच्यते। किन्तु अन्यैः एवं कदाचित् चिन्त्यते तत्र गंगाशब्दस्य प्रवाहरूपार्थः एव भवतु घोषशब्दस्य तावत् तस्मिन् विषये अस्माभिः लक्षणा स्वीक्रियते तथा वक्तुमपि शक्यते। अतः घोषशब्दस्यापि लक्षणया मीनमकरशैवालादिरूपार्थप्रतीतिः स्यात् तावताप्यन्वयानुपत्तेः परिहारात् इति वक्तुं शक्यते। किन्तु अत्र रूढिप्रयोजन अन्यतरदपि लक्षणायाः अङ्गीकारे कारणं भवति। यथा तत्र रूढ्या केचन शब्दाः प्रयुज्यन्ते प्रयोजनमुद्दिश्य केचन प्रयोगाः क्रियन्ते। तत्र कुशलः इति शब्दः वर्तते। कुशलशब्दस्य वस्तुतः अर्थः लुञ् छेदने कुशान् लुनातीति कुशलः इति वस्तुतः अर्थः उच्यते। तत्र कुशाः अत्यन्तं तीक्ष्णाः भवन्ति। तेषां लवनसमये अत्यन्तं जागरूकता अपेक्षिता भवति। किन्तु किञ्चित् प्रमत्तेन कर्तनं क्रियते चेत् महती हानिः सम्भवति। अतः तत्र यथा कुशकर्मकलवनकर्तर्थकस्य कुशलपदस्य निपुणे रूढिः एवं गंगायां घोषः इत्यत्रापि अस्य प्रयोक्तुः गंगायां घोषः इति प्रयोक्तुः कः अभिप्रायः केन अभिप्रायेण अयं प्रयोगः कृतः इत्यपि अस्माभिः चिन्तनीयं भवति। तत्र शैत्यपावनत्वादि प्रतीतिसिद्ध्यर्थं गंगायां घोषः इति प्रयोगः क्रियते। तत्र इदानीं मेनशब्दस्य घोषशब्दस्य मेनशैवालादिषु लक्षणास्वीकारेण किमपि प्रयोजनं नास्ति। अतः प्रयोक्तुः अभिप्रायं मनसि निश्चित्य अत्र लक्षणा स्वीकरणीया भवति। एवं चिन्त्यते चेत्
गंगायां घोषः इत्यत्र शैत्यपावनत्वादिप्रतीतिः प्रयोजनं भवति। अतः यादृशं पावनत्वादि प्रतीयते न हि तादृशं गंगातटे घोषः इत्युक्त्या प्रतीयते। एवञ्च मुख्यार्थबाधः, शक्यार्थसम्बन्धः, रूढिप्रयोजन अन्यतरच्चेति त्रयं लक्षणायां हेतुः भवति। तात्पर्यानुपत्तेरपि प्रवेशे तु चतुष्टयं भवति। इदानीं पुनः एवं चिन्तनीयं, तत्र मूले शक्यार्थोपस्थितौ तद्विषयकान्वयबोधे जाते तस्मिन् वक्तृतात्पर्यविषयत्वेनाप्रामाण्यग्रहे तदितरत्र वक्तृतात्पर्यग्रहे च सति लाक्षणिकार्थबोधः इति मूले नागेशेन लिखितमस्ति। नाम किमर्थम् एतदुक्तमिति चेत् गंगायां घोषः इति प्रयोगे गंगाशब्दस्य लक्षणया तेर्रूपार्थबोधकत्वमेव किमर्थम् अङ्गीकर्तव्यम्? घोषशब्दस्यापि लक्षणया मीनशैवालादिरूपार्थः वक्तुं शक्यते, तावतापि अन्वयानुपत्तेः परिहारः सम्भवति। तर्हि एतादृश गंगाशब्दस्यैव प्रवाहरूप मुख्यार्थं परित्यज्य लक्षणया प्रवाहरूपार्थबोधने किं तात्पर्यम् इति प्रश्नं कृत्वा तस्य समाधानरूपेण एवं नागेशः चिन्तयति, शक्यार्थोपस्थितौ तद्विषयकान्वयबोधे जाते तस्मिन् वक्तृतात्पर्यविषयत्वेन अप्रामाण्यग्रहे तदितरत्र वक्तृतात्पर्यग्रहे च सति लाक्षणिकार्थबोधः इति। यथा गंगायां घोषः इत्युदाहरणे गंगाशब्देन भगीरथखातावच्छिन्न जलप्रवाहनिरूपितवृत्तित्ववान् घोषः इत्यन्वयबोधो जायते। किन्तु जलप्रवाहे घोषस्य उपस्थितिः असम्भवा भवति। अतः अनेन उद्देशेन वक्त्रा अयं प्रयोगः न कृतः इति अस्माभिः ज्ञायते। तत्र प्रवाहे घोषस्य स्थितेरसम्भवात् तां स्थितिं निरूपयितुम् अयं प्रयोगः वक्त्रा न कृतः। अतः वक्तृतात्पर्य अविषयोऽयम् अर्थः इति अप्रामाण्यज्ञाने जाते वक्तृतात्पर्यविषयः अर्थः कः इति जिज्ञासा उदेति। तदानीं शक्यार्थं प्रवाहरूपं परित्यज्य शक्यार्थसम्बद्धः अन्यः अर्थः स्वीक्रियते। अत्रैव वक्तुः तात्पर्यम् इत्यपि निश्चीयते। गंगापदं गंगासम्बन्धितेरं बोधयतु इत्येव वक्तुः तात्पर्यमित्यपि निर्धार्यते। एवञ्च आधेयभावसम्बन्धेन गंगा विशिष्टो घोषः इति ज्ञानम् अप्रमा। यतः गंगायाम् इत्यत्र सप्तम्याः आधारः अर्थः। एवञ्च गंगायाम् इत्यत्र आधाराधेयभावसम्बन्धेन गंगा विशिष्टो घोषः इति ज्ञानम् अप्रमा बाधितार्थविषयकत्वात्। शक्यार्थविषयकशाब्दबोधाभावे लक्षणाबीजस्य तात्पर्यानुपत्तेरप्यसम्भवात्। अतः शक्यार्थपरित्यागेन शक्यार्थसम्बद्धः अन्यः अर्थः यत्र स्वीक्रियते वक्तुः तात्पर्यमपि अत्रैव वर्तते चेत् स एव लाक्षणिकार्थः। एवञ्च लक्षणायाः स्वीकारे प्रथमं शक्यार्थोपस्थितिः, शक्यार्थबाधः, शक्यार्थसम्बन्धश्च हेतुर्भवति। तर्हि इदानीं शङ्का जायते, गंगाशब्दः प्रवाहरूपार्थं परित्यज्य लक्षणया तीररूपार्थं बोधयति चेत् एवमेव सर्वेपि शब्दाः लक्षणया स्वीयम् अर्थं परित्यज्य अन्यान् अर्थान् कदाचित् बोधयन्ति चेत् तर्हि कस्य शब्दस्य को वा मुख्यः अर्थः, को वा लाक्षणिकः अर्थः इति ज्ञातुं न शक्यते इत्याशङ्क्य तत्र नागेशेन एवमुच्यते, प्रसिद्धनानार्थविषयकबोधजनकत्वमेव नानार्थत्वम् इति नातिप्रसक्तं नानार्थत्वम्। संबंधज्ञानं तीरसम्बन्धिप्रवाहबोधकमिदम् इति गंगापदशक्यप्रवाहसम्बन्धितीरमिति वा इति। इदानीम् इयं शङ्का जायते, लोके हरिपदेन कपि मण्डूक सिंह इन्द्रादि बह्वर्थाः बोध्यन्ते। तद्वदेव गंगाशब्दस्यापि लक्षणया तीररूपार्थस्वीकारे बह्वर्थबोधकत्वं स्यात् इति चेत् तथा न। प्रसिद्धनानार्थविषयकबोधजनकत्वमेव नानार्थत्वमिति नातिप्रसक्तं नानार्थत्वम्। हरिपदस्य लोके कपिमण्डूकसिंहाद्यर्थाः सर्वेपि प्रसिद्धाः। लोके गंगाशब्दस्य
प्रसिद्धोऽर्थः प्रवाहः तीररूपार्थस्तु अप्रसिद्धः। अतः नानार्थबोधकत्वं नास्ति। यद्यपि काव्यादिषु कवयः हर्यादिशब्दान् स्वीकृत्य बहुषु अर्थेषु तान् शब्दान् प्रयुञ्जते। तत्र कः शब्दः कमर्थं प्रधानरूपेण बोधयति तमेव शब्दं स्वीकृत्य कवयः प्रयोगं कुर्वन्ति। किन्तु गङ्गायां घोषः इत्यादिषु तावत् तादृशस्थितिः नास्ति। अत्र एकः अर्थः प्रसिद्धः, अन्यः अर्थः अप्रसिद्धः। कवीश्वराणां प्रयोगाः वर्तन्ते, ये प्रसिद्धाः अर्थाः वर्तन्ते, तान् अर्थान् प्रधानीकृत्यैव सामान्यतः कवीश्वराः प्रयोगं कुर्वन्ति। किन्तु क्वचित् लक्षणयापि प्रयोगं कुर्वन्ति। किन्तु अत्र अस्माभिः ज्ञायते, अत्र यत्र अन्वयानुपत्तिर्वा तात्पर्यानुपत्तिर्वा सम्भवति तत्र कवीश्वरस्य अभिप्रायः कः इति विचिन्त्य अस्माभिः लाक्षणिकार्थः स्वीक्रियते। किन्तु तथा एकत्र लाक्षणिकार्थः स्वीकृतः इति हेतोः सर्वत्रापि कवीश्वराः लक्षणया बोधयन्ति इति नियमः नास्ति। यतः ये शब्दाः तत्र प्रसिद्धरूपेण यान् अर्थान् बोधयन्ति साधारणतः कवीश्वराः तेषु अर्थेषु तेषां शब्दानां प्रयोगं कुर्वन्ति। किन्तु क्वचित् लाक्षणिकार्थबोधने अपि ते समर्थाः भवन्ति। तत्र अस्माभिः अयं शब्दः प्रसिद्धरूपेण अर्थं बोधयित्वा अप्रसिद्धरूपेण अर्थं बोधयित्वा इति विचिन्त्य तत्र अस्माभिः निर्णयः कर्तव्यः। ननु गङ्गाशब्देन यथा स्वशक्यसमीपवर्तित्वसम्बन्धेन तीररूपार्थबोधकत्वम् एवं घोषपदेनापि स्वशक्यसमीपवर्तित्वसम्बन्धेन मीनादिबोधापत्तिः इति चेत् तथा नास्ति। सम्बन्धज्ञानं तीरसम्बन्धिप्रवाहबोधकमिदं यं गङ्गापदशक्यप्रवाहसम्बन्धितीरमिति वा भवति। एवञ्च तत्र रूढितः वा प्रयोजनं वा विचिन्त्यैव लाक्षणिकप्रयोगः स्वीक्रियते, लाक्षणिकार्थश्च स्वीक्रियते। अस्य अर्थः गङ्गापदं तीरसम्बन्धिप्रवाहविषयकबोधजनकम् इति पदविशेषिकज्ञानम्, एवं गङ्गापदशक्यप्रवाहसम्बन्धितीरमिति अर्थविशेषिकज्ञानं वा अर्थसम्बन्धज्ञानम्, एवञ्च तटादिविषयकबोधजनकत्वमेव लक्षणा इति भावः। एवञ्च यातावत्पर्यन्तं नागेशेन लक्षणा नाम का भवति, लक्षणा कुत्र सम्भवति, लक्षणायाः लक्षणं किं, कुत्र लक्षणा स्वीकरणीया इत्यादीन् अंशान् विचार्य नागेशः विचार्य इदानीं नैयायिकानां यः अभिप्रायः तम् अभिप्रायं निरूपयति। नैयायिकाः वदन्ति शक्यसम्बन्ध एव लक्षणा इति। शक्यसम्बन्धः एव नाम शक्यः प्रवाहः, तेन सम्बन्धः सामीप्यसंयोगादिसम्बन्धं पुरस्कृत्य तीरत्वविशिष्टतीरस्य वर्तते इति गङ्गाशब्दस्य तीरे लक्षणा इति नैयायिकानाम् अभिप्रायः। अतः शक्यसम्बन्ध एव लक्षणा इति वदन्ति। शक्यार्थेन सम्बन्धः यस्य वर्तते तस्य तीरत्वविशिष्टतीरस्य तत्र शक्यार्थेन सम्बन्धः वर्तते इति गङ्गाशब्दः तीरत्वविशिष्टतीरं बोधयति इति शक्यसम्बन्धः लक्षणा इति वदन्ति। अत्र पक्षेपि संयोगसंयुक्तवृत्तित्वरूपसम्बन्धद्वयरूपा एका लक्षणा। इदानीं पुनः आशंका जायते, यदि तीरत्वावच्छिन्नविषयकबोधजनकत्वस्य लक्षणात्वे नाम तीरत्वविशिष्टतीरं बोधयति चेत् गङ्गाशब्दः लक्षणया, तर्हि तीरतीरत्वयोर्बोधसम्भवेपि लक्षणया तस्याः सम्बन्धत्वरूपस्वीकारे तीरतीरत्वयोः एकस्य प्रवाहसम्बन्धस्य वक्तुम् अशक्यतया नैयायिकमते तयोर्बोधो न स्यात् तीरतीरत्वयोः इति प्रश्नः आगच्छति। नाम तस्य विवरणम् एवं भवति। इदानीं गङ्गाशब्दः प्रवाहरूपार्थं परित्यज्य प्रवाहेन सम्बद्धं तीरं बोधयति इति पूर्वं नागेशेन निरूपितं। किन्तु अत्र नैयायिकाः वदन्ति
प्रवाहेन सम्बद्धं तीरं साक्षात् न बोधयति, किन्तु तीरत्वावच्छिन्न तीरं बोधयति, तीरत्वविशिष्टतीरं बोधयति इत्युच्यते चेत् तर्हि प्रवाहस्य तीरेणैव सम्बन्धः, न तु प्रवाहस्य तीरत्वेन कथं सम्बन्धः भवति। किन्तु भवन्तः तीरत्वयोः तत्र प्रवाहेन सम्बन्धं वक्तुम् अशक्यतया अत्र कथं तीरत्वावच्छिन्नविषयकबोधजनकत्वं भवति इति प्रश्नः जायते। तर्हि एतैः उच्यते शक्तिसम्बन्धे एव लक्षणे इति पक्षेपि संयोगसंयुक्तवृत्तित्वरूपद्वयसम्बन्ध द्वयरूप एका लक्षणा। अत्र अपि न लक्ष्यतावच्छेदके लक्षणा ध्वनिता। नाम संयोगसंयुक्तवृत्तित्वरूपसम्बन्धद्वयरूप एका लक्षणा एव अस्माभिः स्वीक्रियते। अतः प्रवाहसम्बन्धः तीरत्वविशिष्टतीरमेव भविष्यति, तत्रैव लक्षणा अस्माभिः स्वीक्रियते इति नैयायिकैः उच्यते। इदानीं पुनः प्रश्नः जायते, ननु संयोगसम्बन्धः तीरे संयुक्तवृत्तित्वं तु तीरत्वे इति तयोर्भेदात् लक्षणत्वेनाभिमतसम्बन्धानाम् आनन्त्याच्च सम्बन्धो लक्षणा शक्यसम्बन्धो लक्षणा इति लक्षणालक्षणे सम्बन्ध इत्येकवचनम् अनुपन्नं भवति खलु इति प्रश्नः जायते। तत्र लक्षणालक्षणे सम्बन्ध इति जातौ एकवचनम् इति तेषाम् अभिप्रायः। एवञ्च संयोगसम्बन्धस्य तीरे संयुक्तसमवेतस्य तीरत्वे सत्त्वेन सम्बन्धत्वरूप जातिगत एकस्य जातिमतिसम्बन्धे आरोपात् लक्ष्यतावच्छेदकेपि लक्ष्यतावच्छेदकोऽपि लक्षणा सिद्धा, अथवा विशेषणे तीरत्वे संयोगः आरोप्यते इति तीरत्वविशिष्टे तीरे लक्षणा सिद्ध्यति। अथवा लक्ष्यतावच्छेदके तीरत्वे न लक्षणा। उभाभ्यामपि तीरतीरत्वाभ्याम् अनारोपित एकसम्बन्धस्य असम्भवात् पदपदार्थयोः अभेदस्य अध्यस्तत्वात् गंगापदमेव सम्बन्धिज्ञानविधया तीरं स्मारयति। तत्र च अविनाभूतत्वात् तीरत्वस्मृतावपि शाब्दे भानसम्भवात् तत्र वृत्तित्वकल्पने न मानम् इति तेषाम् अभिप्रायः। नन्वेवम् अलक्ष्यस्यापि तीरत्वस्य भानस्वीकारे यस्य कस्या भानापत्तिः भवति खलु इति पुनः प्रश्नः जायते। किन्तु तत्र एवं समाधीयते, लक्ष्यतावच्छेदकतटत्वादिप्रकारकबुद्धिं प्रत्येव विशेष्य तीरादिगत सम्बन्धज्ञानस्य कारणत्वात् नातिप्रसङ्गः। एवञ्च अन्येषां तत्र बोधः न भविष्यति, तत्र तीरत्वविशिष्टतीरस्यैव बोधः भवति इति। अत्र पुनः मूलम् एवं चिन्त्यते, तादृशसम्बन्धज्ञानजन्या तदुपस्थितिरेव लक्षणा स्वविषयसम्बन्धिवाचकत्वेन चैषा पदनिष्ठा वृत्तित्वं तु शाब्दबोधजनकपदपदार्थसम्बन्धत्वम् इति परे। तन्मतेपि स्फुटमेव लक्ष्यतावच्छेदके लक्षणा पदादपि शाब्दबोधे एव न तु स्मृतिः इति तेषाम् आशयः। यत्र कमलानि कमलानि इत्यादौ सौरभविशिष्टकमलबोधः तत्रापि विशिष्टे लक्षणा इति मूले नागेशः तेषाम् अभिप्रायं विस्तरेण निरूपयति। अत्र इदानीम् एतद् मूलविषये किञ्चित् अस्माभिः विचारः क्रियते। ननु वृत्त्या उपस्थितस्य शाब्दबोधे भानमिति नियमभङ्गः इति चेत् तथा न। शक्यसम्बन्धज्ञानजन्या शक्यात् अशक्योपस्थितिरेव लक्षणा इत्यर्थः। गंगापदेन प्रवाहविशेषोपस्थितिः तथा च एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकमिति विधया तीरस्मरणं तदेव च बोधहेतुरिति भवति। ननु विषयतया उपस्थितेः शब्दवृत्तितया तस्याः शब्दधर्मत्व असिद्धिः इति चेत् तथा न। स्वम् उपस्थितिरूपा लक्षणा तद्विषयस्तटादिः तत्सम्बन्धी प्रवाहादिः तद्वाचकत्वं पदे इति स्वविषयसम्बन्धिवाचकत्वेन पदधर्मत्वं तस्याः लक्षणायाः। इदानीं पुनः शङ्का जायते, ननु शक्तेः इच्छारूपतया लक्षणायाश्च ज्ञानरूपतया वैजात्येन वृत्तित्वासम्भवः इति चेत् तथा न। वृत्तित्वं तु शाब्दबोधजनकपदपदार्थसम्बन्धत्वम् इति परे। गंगापदस्य
यः प्रवाहविषये सम्बन्धः यश्च तीरे सः वृत्तिः इत्यर्थः। तीरं प्रवाहसम्बन्धि गंगापदं तीरसम्बन्धि नीरविशेषवाचकम् इत्याकारभेदात्। ननु वृत्तिरूपस्य पदपदार्थसम्बन्धस्य उपस्थितिजनकत्वात् शाब्दबोधजनकेत्ययुक्तम् इति चेन्न। शाब्दबोधजनकपदपदार्थसम्बन्धत्वं वृत्तित्वमिति परे। तन्मतेपि स्फुटमेव लक्ष्यतावच्छेदके लक्षणा। पदादपि शाब्दबोध एव न स्मृतिः इति तेषाम् आशयः। यद्यपि एवमुच्यते प्रथमलक्षणे उपस्थितिः, द्वितीयलक्षणे अवान्तरवाक्यार्थबोधः इति, तृतीयक्षणे उपस्थितेर्नाशात् महावाक्यार्थबोधो न स्यात्। तदानीं शाब्दबोधकारणस्य पदार्थोपस्थितेः असम्भवात् शक्तिसंस्कारद्वारा पदस्य शाब्दबोधजनकत्वे तु नायं दोषः। एवञ्च मतभेदेन लक्षणा पञ्चविधा इति निरूप्यते। तत्र शक्यतावच्छेदकारोपरूपा, संस्काररूपा, सम्बन्धरूपा, सम्बन्धज्ञानरूपा, उपस्थितिरूपा च। तत्र आद्य ग्रन्थकारसिद्धान्तभूता भवति। एषा च लक्षणा द्विधा भवति, गौणी शुद्धा च इति। तत्र स्वनिरूपितसादृश्याधिकरणत्वसम्बन्धेन शक्यसम्बन्ध्यर्थप्रतिपादिका गौणी, तादृश्यसम्बन्धेन यः शक्यसम्बन्धः तत्प्रतिपादिका गौणीत्यर्थः। स्वं नाम शक्यं तन्निरूपितसादृश्याधिकरणत्वसम्बन्धेन इत्यर्थः इति। तदतिरिक्तसम्बन्धेन तत्प्रतिपादका शुद्धा, तदतिरिक्तेत्यस्य सादृश्यातिरिक्तसम्बन्धेन इत्यर्थः। एवञ्च यत्र सादृश्यं प्रधानतया स्वीकृत्य अर्थप्रतिपादनं क्रियते तत्र गौणी भवति। सादृश्यभिन्नसम्बन्धेन यत्र अर्थप्रतिपादनं क्रियते तत्र शुद्धा इत्युच्यते। प्रकारान्तरेण पुनः एषा लक्षणा द्विधा भवति, जहत्स्वार्था अजहत्स्वार्था चेति। तत्र जहत्स्वार्था इत्यस्य जहति स्वानि पदानि यं सः जहत्स्वः। नाम पदानि यं जहति, पदानां तावत् अर्थः एव प्रसिद्धः। अतः यत्र जहत्स्वः नाम अर्थः, जहत्स्वः नाम पदकर्तृकत्यागकर्मीभूतः अर्थः यस्यां लक्षणायां सा जहत्स्वार्था। जहत्स्वार्था न भवति इति अजहत्स्वार्था। तत्र शक्यार्थ अपरित्यागेन इतरार्थलक्षणमाद्य, शक्यार्थ अपरित्यागेन इतरार्थबोधिका इत्यर्थः। ननु स्वार्थपरित्यागस्य क्वाप्यदर्शनात् विशेषणम् इदम् असङ्गतम् इति चेत् तथा न। शक्यार्थपरित्यागश्च येन केनापि रूपेण धर्मेण लक्ष्यार्थान्वयिना अन्वयित्वं। यथा छत्रिणो यान्ति, कुन्तान् प्रवेशय, काकेभ्यो दधिरक्ष्यताम् इत्यादि। तत्र प्रथमे एकसार्थवाहित्वेन रूपेण अच्छत्रिणामिव छत्रिणामपि गमने अन्वयः। तत्र छत्रिणो यान्ति इति प्रयोगः प्रसिद्धः वर्तते। छत्रिणो यान्ति इत्यत्र कः अर्थः? छत्रम् अस्य अस्ति इति छत्री, नाम यस्य हस्ते यः छत्रं धृत्वा गच्छति सः छत्री भवति। किन्तु तत्र ये गमनं कुर्वन्ति ते सर्वेपि छत्रिणः इति नियमेन वक्तुं न शक्यते। यतः केचन अच्छत्रिणः अपि तत्र वर्तन्ते, बाहुल्यतया तत्र छत्रिणः अपि वर्तन्ते। इदानीं छत्रिणः ये वर्तन्ते तान् उद्दिश्य छत्रिणो यान्ति इति प्रयोगः क्रियते। एवञ्च छत्रिशब्दः छत्रि अच्छत्र्यादि साधारणरूपेण अत्र प्रयुज्यते। एवञ्च शक्यार्थ अपरित्यागेन अत्र छत्रिणो यान्ति इत्यत्र शक्यार्थः छत्रग्राहित्वं, तद् अपरित्यागेनैव इतरार्थमपि बोधयति कृत्वा छत्रिशब्दः छत्र्यच्छत्र्यादि साधारणरूपेण प्रयुक्तः इति कृत्वा अयं प्रयोगः ओपन्नः भवति। एवं कुन्तान् प्रवेशय इत्युच्यते। कुन्ताः नाम आयुधविशेषाः, ते तु अचेतनाः। अचेतनानां कुन्तानां प्रवेशक्रियाकर्मत्वस्य असम्भवात् कुन्तिनि पुरुषे संयोगेन
कुन्तः विशेषणं भवति। नाम कुन्तविशिष्टः पुरुषः इत्युच्यते कुन्तशब्देन। तथा च कुन्तिनामेव कुन्तानामपि प्रवेशक्रियायाम् अन्वयः इति अत्रापि अजहत्स्वार्थे भवति। तीक्ष्णत्वं साधारणो धर्मः। एवं काकेभ्यो दधिरक्षताम् इति तृतीये उदाहरणेपि काकपदस्य दध्युपघातके लक्षणया लक्ष्यतावच्छेदकदध्युपघातकत्वरूपेण काकस्यापि क्रियायाम् अन्वयात् अत्रापि अजहत्स्वार्थैव भवति। एवम् इयं गौणी अपि भवति लक्ष्यार्थस्य बिडालादेः सादृश्यसम्बन्धेन शक्यार्थसम्बन्धत्वात्। अथ स्वार्थपरित्यागेन इतरार्थलक्षणं जहत्स्वार्थः भवति। इतः पूर्वं स्वार्थ अपरित्यागेन इतरार्थलक्षणम् अजहत्स्वार्थः इत्युक्तम्। इदानीं स्वार्थपरित्यागेन इतरार्थलक्षणं जहत्स्वार्थः। स्वार्थपरित्यागश्च शक्यार्थस्य येन केनापि रूपेण लक्ष्यार्थान्वयिना अन्वयित्वम्। अतः गां वाहीकं पश्य इत्यादौ न दोषः। अत्र गोसदृशे लक्षणायां गोर्विशेषणत्वेपि न गोः दर्शनक्रियायाम् अन्वयः। एवञ्च लक्ष्यार्थ अनन्वयित्वम् अत्र जहत्स्वार्थः इत्युच्यते। अत्र गोसदृशे लक्षणायामपि लक्षणायां गोर्विशेषणत्वेपि न गोः दर्शनक्रियायाम् अन्वयः। एवं रीत्या यत्र वाक्यार्थे शक्यार्थस्य अन्वयसिद्धये यत्र इतरार्थाक्षेपः इतरस्य शक्यतावच्छेदकावच्छिन्नस्य आक्षेपः प्रत्यायनं तत्र उपादानलक्षणा इत्युच्यते। यथा रूढितः श्वेतो धावति इत्यादौ श्वेतगुणस्य धावनक्रियायाम् अन्वयसिद्धये इतरस्य अश्वत्वाद्यवच्छिन्नस्य बोधनम्। एवं प्रयोजनतः यष्टिः प्रवेशया इत्यत्रापि उपादानलक्षणा बोध्या। एवं बहवः प्रकाराः लक्षणाविषये आलङ्कारिकैः अन्यैश्च शास्त्रज्ञैः निरूप्यन्ते। त्वगादिशब्दानां त्वचाज्ञातमित्यादौ त्वगिन्द्रिये निरूढा लक्षणा। इयं शुद्धजहत्स्वार्था च। यत्र किञ्चिदपि प्रयोजनं नास्ति सा निरूढा लक्षणा। अतएव असतिप्रयोजने शक्यार्थबाधप्रतिसन्धानपूर्वकं तत्सम्बन्ध्यपरार्थबोधे निरूढा लक्षणेति व्यवहारः। अन्यथा रूढिशक्तिरेवेति बोध्यम्। प्रयोजनवतीति कुन्ताः प्रविशन्ति। अत्र भीतिपलायमानवाक्ये कुन्तानां तात्पर्यविषये कुन्तिप्रवेशे अन्वयबाधात् कुन्तपदस्य तत्संयुक्ते पुरुषे लक्षणा कुन्तगततैक्ष्ण्यप्रतीतिः प्रयोजनम्। इयं शुद्धा अजहत्स्वार्था पुरुषविशेषणतया कुन्तानां प्रवेशक्रियायाम् अन्वयात्। एवं गंगायां घोषः इत्यत्र प्रवाहे घोषाधिकरणत्वबाधात् गंगापदेन स्वसम्बन्धितीरं लक्ष्यते। गंगागतशैत्यपावनत्वादिप्रतीतिः प्रयोजनम्। एवमेव गौर्वाहिकः इत्यत्र वाहिके गोत्वबाधात् तत्सदृशे लक्षणा गोसादृश्यं लक्ष्यतावच्छेदकम्। वाहिके सादृश्यमहिम्ना भिन्नप्रकारकोपस्थितावपि गवाभेदप्रतीतिः व्यञ्जनया बोध्यते। इदानीं ननु वाहिके गवाभेदस्य बाधितत्वात् कथं गवाभेदप्रतीतिः इति चेत् इति सन्देहः जायते। तत्र व्यञ्जनाजन्यबोधे बाधज्ञानस्य अप्रतिबन्धकत्वात् व्यञ्जनाजन्यबोधश्च आहार्यः। स्वविरुद्धधर्मधर्मितावच्छेदक स्वप्रकारक इच्छाजन्यं ज्ञानम् आहार्यमित्युच्यते। यथा गौर्वाहिकः इत्यत्र गोत्वाभाववान् वाहिको गोत्ववान् इत्याकारकम् आहार्यज्ञानं। तत्र स्वं गोत्वं तद्विरुद्धो धर्मः गोत्वाभावः। तदवच्छिन्ना धर्मिता गोत्वविषयक गोत्वनिष्ठप्रकारता निरूपिता वाहिकनिष्ठा इति इच्छाजन्य आहार्यज्ञानत्वं सुलभम्। यावत्तच्च भ्रमात्मकमेवेति प्रतिबन्धकत्वाभावः निश्चयात्मकस्य प्रतिबन्धकत्वात्। एवं गंगायां घोषः इत्यत्र च गंगागतशैत्यपावनत्वादिप्रतीतये लक्ष्यार्थबोधानन्तरं व्यङ्ग्यार्थबोधात् प्राक् मध्ये तेरादौ गंगाभेदप्रतीतिः आवश्यकी। ततएव व्यङ्ग्यार्थबोधो जायते। अभेदाध्यवसायादेव
गङ्गागतशैत्यादेः तत्र प्रतीतिः भवति। एवमेव उपकृतं बहु तत्र किमुच्यते सुजनता प्रथिता भवता परं विदधत् ईदृशमेव सदा सखे सुखितमास्तु ततः शरदां शतम् इति काचित् नायिका स्वसखीं प्रति वदति। सा एषा नायिका स्वनायकम् आनेतुं सखीं प्रेषितवती, किन्तु इयं सखी तत्र गत्वा नायकम् आनेतुम् असमर्था नायकेन उपभुज्य आगतवती। तत्र इदानीं तस्य तां दृष्ट्वा अनया अस्याः नायकेन उपभोगः सञ्जातः इति विचिन्त्य, किन्तु तद् व्यक्तरूपेण स्फुटीकर्तुम् असमर्था सती नायिका एवं सूचयति, तत्र उपकृतं बहु तत्र किमुच्यते भवत्या मम विषये महान् उपकारः कृतः। तत्र सुजनता प्रथिता भवता परं मम सखी सती भवती मम कृते महान् क्लेशः भवत्या अनुभूतः। विदधदीदृशमेव सदा सखे सुखितमास्तु ततः शरदां शतं। भवती एवं रूपेण मम कृते प्रयत्नं कुर्वन्ती शरदां शतम् अनेकवत्सराणि सुखरूपेण जीवतु इत्येवं रूपेण सूचितवती। किन्तु अत्र वस्तुतः किं भवति, नायिकया मम विषये भवत्या महत् अन्याय्यमाचरितमस्ति। स्नेहरूपेण स्थित्वा भवत्या एतादृशं कार्यं न कर्तव्यं भवति। मम प्रियम् आनेतुं गतवती भवती आनयने असमर्था भवति चेत् तथैव आगन्तव्यं, किन्तु तेन साकम् उपभोगं प्राप्य आगमनं भवति चेत् त्वया तर्हि महान् अपराधः कृतः, भवत्या महत् शत्रुत्वमाचरितम् इत्येतत् सर्वं मनसि निधाय एवं व्यङ्ग्यरूपेण बोधयति। अत्र वैपरीत्यलक्षणया अपकारादि लक्ष्यते इति लक्ष्यार्थबोधानन्तरम् असाधुत्वरूपव्यङ्ग्यार्थबोधात् प्राक् उपकाराभेदप्रतीतिद्वारैव व्यङ्ग्यार्थबोधः अत्र जायते। केचित्तु गोशब्दस्य जाड्यादिपरत्वे गोर्जाड्यमिति प्रतीत्यापत्तिः, नामार्थयोरभेदे सिद्धान्तविरोधश्च, अतः गौर्वाहीकः इत्यत्र गोपदस्य साधारणधर्माश्रयो जडादिः जडत्वेन लक्ष्यः न सदृशः। तत्र मध्ये गवाभेदप्रतीतिद्वारा गोवृत्ति असाधारण जडत्वं व्यङ्ग्यं प्रतीयते। न च गौर्वाहिको जडः इति पौनरुक्त्यं भवति। लक्षितावच्छेदकान्तरव्युदासे तस्य तात्पर्यं, नाम अयं जडः एव भवति इति लक्षितावच्छेदकान्तरव्युदासार्थं जडशब्दप्रयोगः क्रियते। गौर्वाहिकः इत्यत्र जडत्वमेव लक्ष्यतावच्छेदकं, नान्यदिति द्योतनायैव जडशब्दप्रयोगः इति भावः। सदृशे लक्षणा इति वादिनापि सादृश्यस्य यत्किञ्चित् विशेषधर्मप्रयोज्यतया तत्प्रतीतिः आवश्यकी इति प्रसिद्ध्यादिना सादृश्यप्रयोजकं धर्मं निर्णेयम् इति अन्यथानोपत्या साधारणधर्मविशिष्टे एव लक्षणायां लाघवं वक्तव्यम्। एतेन जडत्वाविच्छिन्ने लक्षणास्वीकारेण गौर्वाहिकः इत्यादौ गोशब्देन गोगतजाड्यादिगुणसदृशजाड्यादिधर्मा एव लक्ष्यन्ते। तैश्च जातिशक्तिनये व्यक्तिलाभवत् स्वाश्रयव्यक्तिलाभः इति परास्तमित्याहुः। अयं भावः। जातिः पदार्थः इति नये घटमानया इत्यादौ जातेः आनयनसम्भवात् जात्या यथा व्यक्तेः आक्षेपः, तथा जाड्यादिधर्मेण अन्यथानोपत्या आश्रयस्याक्षेपेण जाड्याश्रयाभिन्नो वाहिकः इति शाब्दबोधः उपदनीयः। किन्तु लाघवात् जडत्वावच्छिन्ने एव लक्षणायाः उचितत्वात् लक्ष्यमाणव्यधिकरणत्वेन वाहिकस्य गोशब्देन प्रतिपादनासम्भवः इति। केचन ग्रामोदग्धः पुष्पितं वनमित्यादौ ग्रामपदस्य ग्रामावयवे लक्षणा अवयवगतदहनरूपधर्मस्य स्वावयविनि ग्रामे आरोपः इति वदन्ति। एवं पुष्पितं वनमित्यत्रापि वनशब्दस्य वनावयव तरु गुल्म लता पादप वृक्षादिषु लक्षणा
अवयवगतपुष्पितत्वरूपधर्मस्य अवयविनि वने आरोपः इति वदन्ति। किन्तु एतद् भाष्यविरुद्धम्। अर्थवत्सूत्रे भाष्ये आढ्यमिदं नगरं गोमतिदं नगरम् इत्याद्युपपद्धतये आढ्यमिदं नगरम् इत्यकारो मत्वर्थीयः आढ्याः अस्मिन् सन्ति तदिदम् आढ्यमिति गोमत् इदं नगरम् इति मत्वन्तात् मत्वर्थीयो लुप्यते इत्युक्तम्। एवञ्च आढ्यशब्दः अच् प्रत्ययान्तः। एवमेव दग्धादिपदेष्वपि अर्ष आदिभ्योच् इति अच् प्रत्ययेन दग्धगृहविशिष्टो ग्रामः एवं तरुलता पादपविशिष्टं वनम् इति बोधो जायते इति लक्षणायाः आवश्यकता नास्ति। अथवा ईदृशे अवयवमात्रेण सम्बन्धे समुदायवाचक पदप्रयोगस्थलेषु जहत् अजहल् लक्षणा वा अङ्गीकर्तव्या। अवयवस्य दहनकर्मत्वेन सम्बन्धात् समुदायेन असम्बन्धाच्च जहदजहत्वं। किन्तु अत्रापि काचित् अरुचिः वर्तते। आढ्यमिदं नगरमिति भाष्योक्तरीत्या ग्रामोदग्धः इत्यादौ भाष्यकारैः लक्षणायाः अनङ्गीकारात् लक्षणात् नास्त्येवेति जहदजहत्वं वक्तुं न शक्यते। अतः अर्ष आद्यन्तेनैव अत्र निर्वाहः कर्तव्यः। एवञ्च ग्रामोदग्धः पुष्पितं वनमित्यादिषु ग्रामशब्दः न केवलं ग्रामरूपार्थं बोधयति, किन्तु अत्र अर्ष आद्यचित् इत्यनेन अच् प्रत्ययः क्रियते इति तत्र आढ्यमिदं नगरं गोमदिदं नगरम् इत्यादि उदाहरणानि प्रदर्श्य एवं रूपेण दग्धगृहविशिष्टो ग्रामः दग्धः ग्रामोदग्धः इत्यत्र ग्रामशब्दस्य दग्धगृहविशिष्टो ग्रामः एवं तरुलता पादपविशिष्टं वनम् इत्येवं रूपेण बोधः वक्तुं शक्यते इति तत्र लक्षणायाः आवश्यकता नास्ति इति नागेशेन निरूपितं वर्तते। एवञ्च अस्मिन् पाठे एतावत्पर्यन्तं लक्षणा नाम का भवति, लक्षणायाः किं प्रयोजनं, लक्षणा अङ्गीक्रियते वा न वा, अनन्तरं लक्षणायाः विषये नैयायिकानां मतं किं भवति, एवं लक्षणा कतिविधा भवति, ग्रामदग्धादिपदेषु ग्रामो दग्धः पुष्पितं वनम् इत्यादिषु लक्षणा अस्ति वा न वा इत्येते अंशाः अत्र नागेशेन सविस्तरं निरूपिताः वर्तन्ते।